दशमः सर्गः मन्दोदरी दर्शनम्। तत्र दिव्योपमम् मुख्यम् स्फाटिकम् रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनम् दान्तकाञ्चन चित्राङ्गैः वैदूर्यैश्च वरासनैः महार्हास्तरणोपेतैः उपपन्नम् महाधनैः तस्य चैकतमे देशे सोऽग्र्यमाला विभूषितम् ददर्श पाण्डरम् छत्रम् ताराधिपतिसन्निभम् जातरूपपरिक्षिप्तम् चित्रभानुसमप्रभम् अशोकमालाविततम् ददर्श परमासनम् बालव्यजनहस्ताभिः विज्यमानम् समन्ततः गन्धैश्च विविधैर्जुष्टम् वरधूपेन धूपितम् परमास्तरणास्तीर्णम् आविकाजिनसंवृतम् दामभिर्वरमाल्यानाम् समन्तादुपशोभितम् तस्मिन् जीमूतसंकाशम् प्रदीप्तोत्तमकुण्डलम् लोहिताक्षम् महाबाहुम् महारजतवाससम् लोहितेनानुलिप्ताङ्गम् चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदम् सतटिद्गणम् वृतमाभरणैर्दिव्यैः सुरूपम् कामरूपिणम् सवृक्षवनगुल्माढ्यम् प्रसुप्तमिव मन्दरम् क्रीडित्वोपरतम् रात्रौ वराभरणभूषितम् प्रियम् राक्षसकन्यानाम् राक्षसानाम् सुखावहम् पीत्वाप्युपरतम् चापि ददर्श स महाकपिः भास्वरे शयने वीरम् प्रसुप्तम् राक्षसाधिपम् निःश्वसन्तम् यथा नागम् रावणम् वानरर्षभः आसाद्य परमोद्विग्नः सोपासर्पत् सुभीतवत् अथारोहणमासाद्य वेदिकान्तरमाश्रितः क्षीबम् राक्षसशार्दूलम् प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपतः शयनोत्तमम् गन्धहस्तिनि संविष्टे यथा प्रस्रवणम् महत् काञ्चनाङ्गदनद्धौ च ददर्श स महात्मनः विक्षिप्तो राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावत विषाणाग्रैः आपीडनकृतव्रणौ वज्रोल्लिखितपीनांसौ विष्णुचक्रपरीक्षतौ पीनौ समसुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षणनखाङ्गुष्ठौ स्वङ्गुलीयकलक्षितौ संहतौ परिघाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षाविवोरगौ शशक्षतजकल्पेन शुशीतेन सुगन्धिना चन्दनेन परार्धेन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्व देवदानवराविणौ ददर्श कपिस्तस्य बाहुशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ताभ्यां स परिपूर्णाभ्याम् भुजाभ्याम् राक्षसेश्वरः शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः चूतपुन्नागसुरभिः बकुलोत्तमसंयुतः मृष्टान्नरससंयुक्तः पानगन्धपुरःसरः तस्य राक्षससिंहस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् मुक्तामणिविचित्रेण काञ्चनेन विराजितम् मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननम् रक्तचन्दनदिग्धेन तथाहारेण शोभिना पीनायतविशालेन वक्षसाभिविराजितम् पाण्डरेणापविद्धेन क्षौमेण क्षतजेक्षणम् महार्हेण सुसंवीतम् पीतेनोत्तमवाससा
माषराशिप्रतीकाशम् निःश्वसन्तम् भुजङ्गवत् गाङ्गे महति तोयान्ते प्रसुप्तमिव कुञ्जरम् चतुर्भिः काञ्चनैर्दीपैः दीप्यमानचतुर्दिशम् प्रकाशीकृत सर्वाङ्गम् मेघम् विद्युद्गणैरिव पादमूलगताश्चान्या ददर्श सुमहात्मनः पत्नी स प्रियभार्यस्य तस्य रक्षपतेर्गृहे शशिप्रकाशवदनाः चारुकुण्डलभूषिताः अम्लानमाल्याभरणा ददर्श हरियूथपः नृत्तवादित्रकुशला राक्षसेन्द्र भुजाङ्कगाः वराभरणधारिण्यो निषण्णा ददृशे हरिः वज्रवैदूर्यगर्भाणि श्रवणान्तेषु योषिताम् ददर्शतापनीयानि कुण्डलान्यङ्गदानि च तासाम् चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरराजविमानम् तन्नभस्तारागणैरिव मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः तेषु तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः अङ्गहारैस्तथैवान्या कोमलैर्नृत्तशालिनी विन्यस्तशुभसर्वाङ्गी प्रसुप्ता वरवर्णिनी काचिद्वीणाम् परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनीपोतमाश्रिता अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला पटहं चारु सर्वाङ्गी पीड्यशेते शुभस्तनी चिरस्य रमणं लब्ध्वा परिष्वज्येव भामिनी काचिद्वंशं परिष्वज्य सुप्ता कमललोचना रः प्रियतमं गृह्य सकामेव च कामिनी विपञ्चीं परिगृह्यान्या नियता नृत्तशालिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी अन्या कनकसंकाशैः मृदुपीनैर्मनोरमैः मृदङ्गम् परिपीड्याङ्गैः प्रसुप्ता मत्तलोचना भुजपार्श्वान्तरस्थेन कक्षगेन कृशोदरी पणवेन सहा निन्द्या सुप्ता मदकृतश्रमा डिण्डिमम् परिगृह्यान्या तथैवासक्तडिण्डिमा प्रसुप्ता तरुणम् वत्सम् उपगूह्येव भामिनी काचिदाडम्बरम् नारी भुजसंयोगपीडितम् कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलशीमपविध्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशबला मालेव परिमार्जिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ उपगूह्या बला सुप्ता निद्रा बलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्ग्य शुश्रोणीम् प्रसुप्ता मदविह्वला आतोद्यानि विचित्राणि परिष्वज्यापरा स्त्रियः निपीड्य च कुचैः सुप्ताः कामिन्यः कामुकानिव तासामेकान्तविन्यस्ते शयानाम् शयने शुभे ददर्श रूपसम्पन्नाम् अपरां सकपिस्त्रियम् मुक्तामणिसमायुक्तैः भूषणैर्सुविभूषिताम् विभूषयन्तीमिव तत् स्वश्रिया भवनोत्तमम् गौरीम् कनकवर्णाङ्गीम् इष्टामन्तःपुरेश्वरीम् कपिर्मन्दोदरीम् तत्र शयानाम् चारुरूपिणीम् सताम् दृष्ट्वा महाबाहुः भूषिताम् मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तो ननन्द हरियूथपः
आस्फोटयामास चुचुम्बपुच्छम् ननन्द चिक्रीड जगौ जगाम स्तम्भानरोहन निपपात भूमौ निदर्शयन् स्वाम् प्रकृतिम् कपीनाम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे मन्दोदरी दर्शनम् नाम 10मः सर्गः।